वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ सुधामप्यास्वाद्य प्रतिभय जरामृत्युहरिणीं विपज्यन्ते विश्वे विदिशतमखाद्यादिविशदः कराळं यक्षेळं कबलितवतः कालकलना न शम्भोस्तन्मूलं जननितवताटङ्कमहिमा शरज्योत्स्ना शुद्धां ससीतजटादूटमकुटां वरत्रासत्राणस्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधसते मधुक्षीरद्राक्षामधुरिमधुरीणाह्वणितयः कर्कोटकस्य नागस्य दमयञ्च नलस्य च ऋतुपर्णस्य राजर्षेर्कीर्तनं कलिनाशनं हरे केशव गोविन्द वासुदेव जगन्मय इतीरेन्ति ये नित्यं नहितान् बाधते कलिः शिवशङ्कररुद्रेश नीलकण्ठत्रिलोचन इति जल्पन्ति एवापि कलिस्तान्नापि बाधते महादेव विरूपाक्ष गङ्गाधर मृडाव्यय इत्थं वदन्ति ये विप्रा त्रेकुतार्धा न संशयः जनार्दन जगन्नाथ पीताम्बरसराच्युत इति वा प्रचरन्ति न च तेषां कलेर्भयम् धर्मो विवर्धति युधिष्ठिरकीर्तनेन पापं प्रणश्यति वृकोदरकीर्तनेन शत्रुर्विनश्यति धनञ्जयकीर्तनेन माद्रीसुतौ कथयतां न भवन्ति रोगाः।